डीएसए समाचारे भवतां स्वागतमस्ति। अहमस्मि प्रतिश्लोहनी। प्रारम्भ क्रियते प्रमुख समाचारे व्यः। छात्रैः अमेरिका महाविद्यालयः प्रवेशः विधिः अवगतः। शिक्षा प्रसार विस्तारः डियरवाक अध्ययन केन्द्र मोबाइल ऐप अनुप्रयोग प्रारभते। परम्परायाः उत्सवः डियरवाक सिफल विद्यालये आदिवासी दिनं सामुदायिक सेवा कार्यक्रमः। अतः परं समाचाराः विस्तृतीक्रियन्ते। शिक्षा प्रसार विस्तारः डियरवाक अध्ययन केन्द्र मोबाइल ऐप अनुप्रयोग प्रारभते। अस्मिन् विषये एक संवादः। नेपालदेशस्य शिक्षाक्षेत्रे एकः प्रमुखः समस्या गुणवत्तापूर्ण शिक्षकाणाम् अभावः। डीएलसी इयं न्यूनता दृश्यश्रव्यपाठैः निवारयति। यैः कक्षासु शिक्षकाभावेपि अथवा अतिरिक्त सहायतायाः आवश्यकतायां सत्यां कोऽपि छात्रः पृष्ठतः न पतति। येषु विद्यालयेषु पर्याप्ताः शिक्षकाः सन्ति तत्रापि यते पाठाः छात्राणां शिक्षकाणां च कृते मूल्यवान् शिक्षणसहायकसाधनानि पुनरावलोकन उपकरणानि च भवन्ति। डीएलसी अनुप्रयोगस्य आरम्भेण छात्राः इदानीं स्वकीयैः मोबाइल साधनैः साक्षात् 3500 दृश्य श्रव्यपाठान् प्राप्तुं शक्नुवन्ति। अयम् अनुप्रयोगः नेपाली, आङ्ग्लभाषा, गणितं, विज्ञानं, सामाजिक अध्ययनं च इत्येतान् विषयान् चतुर्थश्रेण्याः एकादशश्रेण्यन्ताय छात्रेभ्यः प्रयच्छति। द्वितीयस्तरीयाः छात्राः अमेरिकादेशस्य विश्वविद्यालये प्रवेशं प्राप्तुम् एकं सूचनाप्रदं सूत्रम् उपाविशन्। प्रिन्स्टन् विश्वविद्यालयात् आगतया श्रीमत्या सुरजदायी मुखराम इति अनया एतत् सत्रं सञ्चालितम्। छात्रैः प्रवेशार्थं कालावधिः आवश्यकानि प्रमाणपत्राणि परीक्षण आवश्यकताश्च ज्ञाताः। तैः आकर्षकानि निबन्धानि लिखितुं व्यावहारिकी रणनीतिः अपि अधिगता। परम्परायाः उत्सवः डियरवाक सिफल विद्यालये आदिवासी दिनम्। अस्मिन् विषये एक संवादः। डियरवाक सिफल विद्यालये हर्षेण आदिवासी दिनम् अनुष्ठितम्। कर्मचारिणः स्वस्य सांस्कृतिकं पृष्ठभूमेः समृद्धं वैविध्यं सम्मानयितुं गर्वेण पारम्परिकं जातीयं परिधानं धृतवन्तः। विद्यालयसमुदायः एकत्रितः सन् एकं जीवन्तं सामूहिकभोजं पॉटलक आयोजितवान् यत्र सर्वे पारम्परिकान् व्यञ्जनान् सहभागितवन्तः। यही आदिवासी संस्कृतीनां विशिष्टाः स्वादवः कथाश्च प्रतिबिम्बिताः। सामुदायिक सेवा कार्यक्रमः। समाजस्य सहनागरिकाणां देशस्य च प्रति दायित्वबोधं संस्थापयितुं प्रयत्नरत डियरवाक सिफल विद्यालयः सन् 2021 तमे वर्षे सामुदायिक सेवा कार्यक्रमम् आरब्धवान्। तं सार्थकं प्रयत्नम् अनुवर्तयन्तः 2025 तमे वर्षीय द्वादश कक्षास्थाः छात्राः नियमराज आचार्य, विनीत कायस्थ, रितेश पौडेल, नितेश सिंह विष्ट, अमन बास्तोला च इति ते क्रमेण चितवन, सप्तरी, धादिङ, ललितपुर स्थितेषु विद्यालयेषु सामुदायिक सेवा कार्यक्रमेषु सक्रियतया भागम् उढुः। अतः परं संक्षिप्त समाचाराः। डियरवाक सिफल विद्यालये विज्ञान म्याराथन आयोजितः। सिफलः विद्यालयेन प्राथमिक मध्यमस्तरीयानां छात्राणां कृते विज्ञान म्याराथन 2082 इति कार्यक्रमः सफलतया आयोजितः। कक्षा 5-6 च सांस्कृतिकसन्ध्यायाः आयोजनं छात्रैः नृत्यं, गानं, नाटकं, योगं, तेक्वान्दो, चित्रकलां च प्रदर्शयित्वा स्वप्रतिभा दर्शिताः। अभिभावकाः तेषां प्रदर्शनं दृष्ट्वा अतीव प्रसन्नाः अभवन्। एषः उत्सवः छात्राणां सृजनशीलतायाः आत्मविश्वासस्य च एकः उत्तमः अवसरः आसीत्। प्रथमकक्षायाः सम्भाषण प्रतियोगिता सम्पन्ना। सिफलः प्रथमकक्षायाः छात्राणां कृते डीएसएस सम्भाषणम् इति विषयसत्रम् आयोजितम्। विद्यालये एकादशकक्षायाः नूतनछात्राणां कृते एकः प्रारम्भिककार्यक्रमः आयोजितः। तैः नूतनं वातावरणं ज्ञातम्। उच्चकक्षायाः छात्रैः विविध क्लब् सभा वर्षाय योजनाः निर्मिताः। विद्यालयस्य शिक्षकैः दृश्य श्रव्य सामग्री निर्माणस्य प्रशिक्षणं प्राप्तम्। साधुवादः।